श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ताये भक्ताः स्वं परिपासते ये चापक्षरमव्यक्तं तेषां च योगवित्तमाः। श्रीभगवानुवाच मय्यावेश्य मनो एव युक्ता उपासते श्रद्धया परयोपेता तेने युक्ततमा मताः ये त्वक्षरमणि देह्यम् अव्यक्तं परिपासते सर्वत्र गमचिन्त्यं च कूटस्थमग्नं विभुम् संनियम्येन्द्रिये ग्रामं सर्वत्र समुबुद्धयः ते प्रब्रुवन्ति मामेव सर्वभूतैते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहभक्तिरवाप्यते। एतु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धस्ता वृत्तिसंसारसागरात् भवामिनाशिरात् पार्थ। मय्या वेशितचेतसां मय्येव मनः आदस्व मयि बुद्धिं निवेशय निवशिष्यति मय्येव अतो ऊर्ध्वं न संशयः। अथ चित्तं समाधातु न शक्नोषि मयि स्थिरम् अभ्यासेन मत्तोऽसि मत्कर्म परमो भव मदस्तमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि अचैतदप्यशक्तोऽसि कर्तुं मद्योगवासितः सर्वकर्मफलत्यागं ततः कुरु यथार्थवान्। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहभक्तिरवाप्यते। संतुष्टा सततं योगी यथात्मा दृढनिश्चयः मयि अर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। यस्मान्नो विजते लोको लोकान्नो विजते च यः हर्षामर्षाभयोस्वेगहै मुक्तो यस्य च मे प्रियः तेषामहं अद्वेष्टा सर्वभूतानां मैत्रकरुणेव तं निर्ममो निरहङ्कारः समदुःखसुखक्षमे तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो ये तु धर्म्यामृतमिदम् यतोक्तं परिपासते सर्वत्र गमचिन्त्यं च कूटस्थतः ततः कुरु यथार्थवान्। क्लेशोऽधिकतरस्तेषाम्